देवः पुरुषः पुराणः। वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च। नमो नमस्तेऽस्तु सहस्रकृत्वं पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व। अनन्तवीर्यामितविक्रमस्त्वं नोषितपुंसि सर्वः। सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं पदं यच्छापहासात्तमसत्कृतोऽसि विहारशय्यासनभोजनेषु एको तवाप्यच्युत तत्समक्षं तक्षामये त्वामहमप्रमेयं। पितासि लोकस्य चराचरस्य त्वमश्च पूज्यश्च गुरुर्गरीयान् न सत्समोऽस्तव्यधिकः कुतोऽन्यः प्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायम्